ஸ்ரீ ஸ்ரீஹரே நமஹ ஹரே ராம ஹரே ராம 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 ஹரே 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 கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே ஹரே இப்பொழுது ஸ்ரீமத் பாகவதத்தை அடிப்படையாக கொண்ட ஸ்ரீமன் நாராயணியத்தில் எழுபத்தி ஆறாவது தசகத்தின் ஸ்லோகங்களை முதலில் மெதுவாக சொல்கிறேன் பின்பு சிறிது வேகமாக சொல்கிறேன் நீங்கள் வீட்டில் இருந்தபடியே பார்த்து பாராயணம் செய்து கொள்ளவும் इपुल् मुदल् श्लोकम् गत्वा सा अथ चतुष्षष्टिमात्रैः अहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टम्

गत्वा सान्दीपणिमथ चतुष्षष्टिमात्रैः अहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थम्

ராகினோ ருద్ధவம் தம் கிஞ்சா முஷ்மை பரமสุகுர்தே பக்தவர்யாயதாசாம் பக்த्योத்ரேகம் சகல भुवனே दुर्लभம் दर्शयेश्यன் இப்போழுது இரண்டாவது அடை स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्रागिणोरुद्धवं तम् किञ्चामुष्मै परमसुहृदे भक्तवर्यायतासाम् भक्त्योद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् इ श्लोकम् त्वन्माहात्म्य प्रथिमपि शुनम् गोकुलं प्राप्यसायं सायं त्वद्वार्ताभिर् बहुसरमया आप्तनन्दं यशोदा प्रातर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरम् சமீ இப்பொழுது இரண்டாவதுடவை ன்மாத்ம பிரிமிஷு சயம் ஃபந்த் வாத்துசரம்தசோத प्रातर्दृष्ट्वा मणिमयरथम् शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरम् त्यक्तकार्य समीयुः इवद् श्लोकम् दृष्ट्वा चैनं तदुपमसत् वेशभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितानि उच्चकैस्तानितानि हृद्वलापाः कथमपि पुनः गद्गदां वाचमूचुः सौज सौजन्यादीन् निज परभि अप्यलं विस्मरन्त्य दृष्ट्वा mm -hmm. चैनं त्वदुपमलसत् वेशभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितानि उच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादीन् निज अप्यलं विस्मरन्त्य ऐन्दाव श्लोकम् श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशा हरे नाथ पाया आश्लेषानाम् अमृतवपुषो हन्तते चुम्बनानाम् उण्मादानां कुहकवचसाम् विस्मरेत् कान्तका वाम् इप्पुद् इरडादरम् श्रीमन् किं त्वम् पितृजनकृते प्रेषितो निर्दयेन क्वासौकान्तो नगरसुदृशाहरेणाथ पाया आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानाम् कोहगवचसाम विस्मरेत्कांतगावा इप्युद् 6వ శ్లోకం రాసక్రీడా లూలితలలితం విష్లథ కేశపాశం మందోద్భिन्न శ్రమజలకణం लोभनीयं त्वदङ्गम् कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादद् भुवनमदन त्वत्प्रियास्त्वां विलेपुः रासक्रीडाल् रासक्रीडाल्लितम् केशपाशम् मन्दोद्भिन्न श्रमजलकणम् लोभनीयं त्वदङ्गम् कारुण्याब्धे सकृदपि समालिङ्गितम् दर्शयेति प्रेमोन्मादाद् भुवनमदन त्वत्प्रियास्त्वां विलेपुः इपुावत् श्लोकम् एवं प्रायैः विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिः मुदितमतिभिः त्वन्मयाभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि इदी इरवै एवं प्रायैर्विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् ोथविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिः त्वन्मयाभिर्वधूभिः तत्तद्वार्तासरसमनयत् कानिचिद्वासराणि इदव श्लोकम् त्प्रोद्घानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथः सैव चेष्टाः प्रायः त्वदनुकृतयः त्वन्मयं सर्वमेवम् दृष्ट्वा तत्र व्यमुहदधिकम् विस्मया तु इरण्डादवत्प्रोद्घनैः सहितमणिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथः सैव चोत्स्वापलापा चेष्टाः प्रायस्त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा विस्मयात् उद्धवोयम् इन्बाव श्लोकम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वत् त्वत्किम् मौनं कलयसि सखे

धायामे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वत् मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम्, ैरमयदयं त्वत्प्रियामुत्पलाक्षी इ पतावद् श्लोकम् एष्यामिद्राक् अनुपगमनं केवलं कार्यभाराद् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यात् इति तव गिरा सोकरो निर्व्यथास्ता इरण्डादवि येषामिद्रकनुपमगन् अनुपगमनं केवलं कार्यभाराद् विश्लेषेऽपि स्मरण दृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्तव गिरा सोकरो निर्व्यथास्ता इ श्लोकम् एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलात् उद्धवं तं दृष्ट्वा हृष्टो गुरु पुरपते पाघी मामयौघात इपुल 2 अडव एवम भक्ति सकल भुवने नेक्षितान श्रुता वा किम शास्त्रौ गई किमिह तपसा गोपिकाभ्यो नमोस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपरपते पाहि मा श्रीहरे नमः हरे राम हरे राम राम राम, राम हरे हरे ஹரே கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே ஹரே இத்துடன் இந்த தசகம் பூர்த்தி அடைந்தது இனி அடுத்த தசகத்தை அடுத்த வீடியோவில் பார்க்கலாம் லோகா லோகாசமஸ்துனோ கிருஷ்ணா நாராயண்